श्रीबुधस्तोत्रम्। नमो बुधाय विज्ञाय सोमपुत्राय ते नमः। रोहिणी गर्भसम्भूत कुङ्कुमच्च विभूषित सोमप्रियसुदानेक शास्त्रपारगवित्तमः। रौहिणेय नमस्तेस्तु निशाकामुकशूनवे। सोमप्रियसुदानेक शास्त्रपारगवित्तम। रौहिणेय नमस्तेस्तु निशाकामुकशूनवे। पीतवस्त्रपरिधान स्वर्णतेजो विराजित स्वर्णमालाभरण स्वर्णदानगरप्रिय। नमो प्रतिमरूपाय रूपाणां प्रियकारिणे। विष्णुभक्तिमते तुभ्यं चेन्दुराजप्रियङ्कर। सिंहासनस्थो वरदः कर्णिकारसमद्युतिः। गड्गशर्मगदापाणिः सौम्योऽस्तु सुखप्रदः। स्थिरासनो महाकायः सर्वकर्मावबोधकः। विष्णुप्रियो विश्वरूपो महारूपो ग्रहेश्वरः। बुधाय विष्णुभक्ताय महारूपधराय च सोमात्मजस्वरूपाय पीतवस्त्रप्रियाय च। अग्रवेदी दीर्घश्मश्रुः हेमाङ्गः कुङ्कुमच्छविः। सर्वज्ञः सर्वदः सर्वः सर्वपूज्यो ग्रहेश्वरः। सत्यवादी खड्गहस्तो ग्रहपीडानिवारकः। सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। एतानि बुधनामानि प्रातरुत्थाय यः पठेत् न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। इत्येतत् स्तोत्रमुत्थाय प्रभाते पठते नरः न तस्य पीडापाधन्ते बुद्धिमोक्ष भवेत् सुधीः। सर्वपापविनिर्मुक्तो विष्णुलोकं च गच्छति। बुधो बुद्धिप्रदाता च सोमपुत्रो महाद्युतिः। आदित्यस्य रथे तिष्ठन् स बुधप्रियतां मम। इति श्रीबुधस्तोत्रं सम्पूर्णम्।